धर्मपत्न्याः आचार्य କମିଟି ମେମ୍ବରର ସମସ୍ତ ଲୋକଙ୍କୁ ବି ଧନ୍ୟବାଦ। ସେମାନେ ଖୁବ୍ ସୁନ୍ଦରରେ ଏଠି ପରିଚାଳନା କରୁଛନ୍। ଆମେ ଏତେ ଦୂରରୁ ଆସିକି ବି ଏଠି ବହୁତ ସୁନ୍ଦର କିନା ପୂଜା ପାଠ ଚଲେଇଛୁ। ବାକି ନବରାତ୍ରିର ଆଜି ଲାଷ୍ଟ ଦିନ ହେ। ସମସ୍ତ କନ୍ୟାମାନଙ୍କୁ ଖାଇବାକୁ ଡକା ହେଇଛି। ଖାଇବାକୁ ଦେଲୁ, ପୂଜା ପାଠ ବି କଲୁ। ଏଠି ପୂର୍ଣ୍ଣ ଆହୁତି ବି ଖୁବ୍ ସୁନ୍ଦର କିନା ବି ହବା। ଆମେ ବହୁତ ଖୁସି ଅଛୁ ସବୁ। मैं पिछले 10 दिनों से यहाँ पर मंदिर में हूँ, यहाँ की कार्यकर्ता में शामिल हूँ। तो आप सभी से निवेदन है, हमारे भारत में जो अभी युद्ध चल रहा है, बाहर से चल रहा है, जिससे हमको थोड़ी सी असुविधा हो रही है, माता से सभी निवेदन करें, माता की पूजा करें, माँ का यज्ञ करें और ये सबसे छुटकारा पाने की माँ से निवेदन करें। मैं सबसे आपसे ये निवेदन करती हूँ, आप भी सब माता की सेवा करें। धन्यवाद। ॐ श्रीगुरुभ्यो नमः। श्रीपरमगुरुभ्यो नमः। श्रीपरात्परगुरुभ्यो नमः। श्रीपरमेष्टिगुरुभ्यो नमः। सर्वेभ्यो गुरुवर्गेभ्यो नमो नमः। शिव उवाच। सिद्धकुञ्जिकास्तोत्रम्। शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेण चण्डिजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सुकृतं नापि ध्यानं च नान्यासु न च वार्चनम्। कुञ्जिकापाठमात्रेण दुर्गपाठफलं लभेत्। अतिगुह्यतरं देवीं देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वायोनिरिव पार्वती। मारणं मोहनं वैश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिध्यति कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्राः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ग्लौं हुं जुं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वलं हंसं लङ्ख्यं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै, नमस्ते मधुमर्दिनी, नमः कैटभहारिण्यै, नमस्ते महिषार्दिनी, नमस्ते शुम्भहन्त्री च निशुम्भासुरघातिनी। जाग्रतं महादेवी जपं सिद्धं कुरुष्व मे। ऐङ्कारि सृष्टिरूपायि ह्रीङ्कारि प्रतिपालिका क्लीङ्कारि कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च जयकारि वरदायिनी विच्चे च भयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं धुर्जटिः पत्नी बां बीं बूं वागधीश्वरी क्रां क्रीं क्रूं कालिका देवी शां क्षीं शूं मे शुभं कुरु। हुं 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 हुङ्काररूपिण्यै जं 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 जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवि भद्रे भवान्यै ते नमो नमः। आं कां चां तां तां पां जां सां बीं दुं ऐं बीं हां ख्यं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा शां शीं शुं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे। अभक्तेनैव दातव्यं गोपितं रक्ष्य पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं तथा। रुद्रयामले गौरीतन्त्रे शिवपार्वती संवादे सिद्धकुञ्जिका स्तोत्रं भगवति दुर्गादेव्याः वामकरे समर्पयामि। नमो नमः।